शिवकवसं बलश्रुतिः ऋषभवच इत्येतत् इत्ये कवचं सैवं वरदं व्याहृदं मया सर्वपादाप्रशमनं रहस्यं सर्वदेहिनां यः सदा दारयेन्मर्द्य सैवं कवचमुत्तमं न तस्य जायते क्वापि भयं शम्भोरनुग्रहात् क्षीणायुर् क्षीणायुर्मृत्युमापन्नो महारोगहे दा माहारोगह धोपि वा सत्यसुगमवाप्नोदि दी विन्दति सर्वदारिद्र्यशमनं सोमाङ्गल्यविवर्धनं यो दत्ते कवचं सैवं स देवैरपि पूज्यते महापादगसङ्गादैर्मुच्यते दे शोभपादगैः देहान्ते शिवमाप्नोति शिववर्मानुभावतः त्वमपि श्रद्धयावत्सैवं कवचमुत्तमं धारयस्व मया दत्तं सत्यश्रेयो ह्यवाब् ह्यवाब् ह्यवाप्स्यसि सुधौ वा इत्युक्त्वा ऋषभो योगी तस्मै पार्थिवसूनवे तदौ सङ्गं महारावं खड्गं चारिणीशूदनं पुनश्च भस्म संमन्त्र्य भस्म सम्मन्त्र्य तदङ्गं सर्वदोस्पृशत् गजानां गजानां षट्सहस्रस्य द्विगुणं च बलं तदौ प्रभावात्सं भस्मप्रभावात्संप्राप्य बलैश्वर्य त्रिधिस्मृतिः सुसूबे सरदर्ग इव श्रिया तमाह प्राञ्जलिम्भूय स राजनन्दनम् एष मया दत्तस्तभोम एष तद्द तद्दस्तभो मन्त्रानुभावतः सितदारमिमं खड्गं यस्मै दर्शयसि स्फुटं स सत्यो म्रियते चत्रुः साक्षान्मृत्युरभि स्वयम् अस्य सङ्गस्य निह्रादं ये श्रृण्वन्ति दवाहिताः ते मूर्छिता पदिष्यन्ति न्यस्तशस्त्राविच्छेदनाः दिव्यौ प्रसन्य पर पर परसैन्य परसैन्यविनाशिनौ आत्मसैन्यस् आत्मसैन्य स्वबक्षाणां शौर्यते जो येदयो च प्रभावेन सैवेन कवचेन च द्विषट् द्विषट्सहस्रनागानां बलेन महदापि च भस्मधारणसामर्थ्या च भस्म भस्मधारणसामर्थ्या शत्रुसैन्यं विजेष्यसि प्राप्यसिंहासनं पैत्र्यं गोब्दासी पृथिवीमिमाम् इति भद्रायुषं सम्यगनुशास्य समादृगं ताभ्यां सम्बूजितसोद ताभ्यां योगी स्वैरग स्वै रगदीर्ययौ इति श्रीस्कान्दमहापुराणे ब्रह्मोद्द ब्रह्मोदब्रह्मोद्धरखण्डे शिवकवचप्रभाववर्णनं नाम द्वादशोऽध्याय सम्पूर्णः